प्रार्थनां करोतु कृपया कोऽपि। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमस्सर्वेभ्यः। सन्धिविषये वयम् एतावत्पर्यन्तं सूत्राणि पठितवन्तः। गीताप्रवेशस्य अध्यायान् अपि पठितवन्तः। तत्रत्य सर्वान् अभ्यासान् प्रायः न कृतवन्तः, तर्हि तदपि कुर्मः। तथैव इतः परं कस्याश्चित् रचनायाः पठनं कुर्मः इति प्रायः सर्वेषाम् अभिप्रायः इति मन्ये। तत् चिन्तयित्वा संक्षेपरामायणं नाम्ना एका रचना अस्ति, तस्य पठनं कुर्मः इति मम चिन्तनमस्ति। तस्य विषये एक लिङ्क् अपि प्रेषितवान् अहं वाट्साप् मध्ये, प्रायः सर्वे प्राप्तवन्तः इति मन्ये। आं प्राप्तवन्तः। हा, सर्वे प्राप्तवन्तः वा? अन्ये अपि प्राप्तवन्तः वा? न महोदय। अस्तु, वाट्साप् मध्ये एव प्रेषितवान् अस्माकं इदानीमेव। गणे अस्ति भगिनी। एकनिमिषं, प्रायः सा न दृष्टवती तावत्पर्यन्तं। मम WhatsApp is not giving notifications. अस्तु अस्तु, तर्हि अत्र मध्ये अस्ति। भवान् प्रेसेण्ट् कर्तुं शक्नोति किल? एकनिमिषम्, अत्र लिङ्क् अपि प्रेषयामि गूगल् मध्ये अपि। संक्षेपरामायणं PDF अस्ति। हा, तर्हि मम चिन्तनमस्ति, प्रायः बहुकालात् आरभ्य व्याकरणस्य पठनम् अत्र अभवत्। तर्हि कस्यचित् अन्यस्य पठनं भवति चेत् तेन विषयपरिवर्तनमपि भवति। यान् विषयान्, व्याकरणविषयान् वयम् एतावत्पर्यन्तं पठितवन्तः, तस्य कः वा विनियोगः भवति इत्यपि द्रष्टुं शक्नुमः। विनियोगः इत्युक्ते अप्लिकेशन्। तत् चिन्तयित्वा यत् तस्य आरम्भं कुर्मः, तर्हि यान् विषयान् अस्माभिः वयं पठितवन्तः, तेषामपि विस्मरणं मा भवतु इति कारणात् प्रत्येकायां कक्षायां किञ्चित् समयः कश्चन समयः तस्य विषये अपि यापयामः। यत् पठितवन्तः तत्रत्य कस्यचित् किञ्चित् अंशं गृहीत्वा तस्यापि पुनरावलोकनं कुर्मः यावत् शक्यं तावत्। तर्हि अग्रे सरेम, द्रक्ष्यामः कथं वा पूर्वे पठिताः विषयाः अस्माभिः स्मर्तव्याः, नूतनस्य विषयस्य अपि अध्ययनं कुर्मः इति चिन्तनं तु अस्ति। कथं वा कर्तुं शक्नुमः, द्रक्ष्यामः। अस्तु, स्मिता महोदया अपि आगतवती। तर्हि लिङ्क् प्राप्तवन्तः वा सर्वे? अस्तु, तर्हि अत्र प्रायः 100 श्लोकाः सन्ति। अस्यां रचनायां 100 श्लोकाः सन्ति। कथं वा एतस्य पठनं कुर्मः इति एकवारं चिन्तयामः, चर्चां कुर्मः। यथा पूर्वमपि अस्माभिः कृतमस्ति, प्रायः तत्र एका प्रक्रिया अस्ति। कस्य श्लोकस्य पठनार्थम् एका प्रक्रिया अस्ति। तत्र तस्य शास्त्रोक्तनाम अपि अस्ति, अहं न स्मरामि इदानीं, वदामि अनन्तरं। तत्र खण्डान्वयः इति भवति प्रायः।
आकाङ्क्षानुगुणं पठनम् इति तत्र मुख्य अंशः। इत्युक्ते श्लोके यानि पदानि सन्ति तेषां कः वा अन्वयः, तत्र क्रियापदं किं, क्रियापदम् अनुसृत्य के प्रश्नाः प्रष्टुं शक्नुमः, कान् प्रश्नान् प्रष्टुं शक्नुमः इति एका प्रक्रिया अस्ति। अस्माभिः पूर्वं दृष्टमेव अस्ति। तथा एव अग्रे सरेम। तर्हि अत्र तस्मात् पूर्वं श्लोकस्य विषये यथा अत्र एकवारं वदामि के अंशाः सन्ति। कःपि श्लोकः भवतु, तत्र प्रथमं सोपानम् अस्ति पदच्छेदः। अत्र लिखामि एकवारं सोपानानि, तेन प्रायः सौकर्यं भवेत्। तस्मात् पूर्वं कोऽपि प्रश्नः अस्ति वा कस्यचित्? विनियोगः इत्युक्ते डिस्ट्रिब्यूशन् अपि वा? अप्लिकेशन् इति चिन्तयतु इदानीम्। एवं वा? डिस्ट्रिब्यूशन् नास्ति। विनियोगः इति अप्लिकेशन् इति चिन्तयतु। तर्हि श्लोकस्य कोऽपि श्लोकः अस्ति चिन्तयतु इति। श्लोकः तर्हि प्रथमं सोपानं किं? पदच्छेदः। स्क्रीन् शेर् न कृतवान् वा? क्षम्यतां। स्मरणाय धन्यवादाः। दृश्यते वा इदानीम्? अस्तु। तर्हि प्रथमं सोपानं पदच्छेदः। पदच्छेदः इत्युक्ते श्लोके यानि पदानि सन्ति तत्र कुत्र कुत्र सन्धिः अस्ति इत्यस्य अवलोकनं। सन्धिम् अभिज्ञाय तत्र सन्धिं चिन्तयित्वा पदच्छेदः कुर्मः। तत्र पदानां भिन्ना रचना इति न आवश्यकी इत्यस्मिन् सोपाने। अस्मिन् सोपाने केवलं पदच्छेदः। श्लोके यानि पदानि सन्ति येन क्रमेण सन्ति तथैव तेषां चिन्तनं, किन्तु यत्र कुत्र सन्धिः दृश्यते तत्र पदच्छेदः कुर्मः इति प्रथमं सोपानं। तदनन्तरं भवतु पदपरिचयः। पदपरिचयः इत्युक्ते प्रायः सर्वे चिन्तयितुं शक्नुवन्ति। एकमेकं पदं गृहीत्वा तस्य पदस्य विश्लेषणम् इत्युक्ते तस्य पदस्य यदि पदं नामपदमस्ति चेत् तस्य पदस्य विभक्तिः का, वचनं किं, लिङ्गः कः इत्यस्य चिन्तनं। क्रियापदमस्ति चेत् तस्य धातुः कः, लकारः कः, पुरुषः, वचनं, धातुः, लकारः इत्येतेषां चिन्तनं। तदनन्तरं भवतु आकाङ्क्षा इत्येकं सोपानम् अस्ति। एतत् सर्वम् एक संस्कृतभारत्याः एकं पुस्तकमस्ति, तत्रापि अस्ति। अनन्तरं दर्शयामि। समीपे अस्ति वा? उत्तमम्। आकाङ्क्षा इत्युक्ते किं भवति? तत्र आरम्भे क्रियापदं किम् अस्ति तत् चिन्तयित्वा अन्यानि सोपानानि, अन्ये प्रश्नाः के भवितुम् अर्हन्ति इत्यस्य चिन्तनं। यदि क्रियापदमस्ति गच्छति इति, तत्र आरभ्य गच्छति, कः गच्छति, कुत्र गच्छति, कस्मात् गच्छति इत्येतेषां प्रश्नानां चिन्तनम् अस्माभिः दृष्टमेव अस्ति पूर्वमेव। तर्हि समीपे तत् पुस्तकमस्ति चेदपि मा उद्घाटयतु, इदानीमेव पठनं कुर्मः। तदनन्तरं पुस्तकस्य अपि यदि आवश्यकता अस्ति चेत् तं गृहीत्य अग्रे सरेम। आकाङ्क्षा इति अन्यत् सोपानं। तदनन्तरम् अन्वयः। अन्वयः इत्युक्ते किम्? अन्वयः इत्युक्ते पदानां श्लोके पदानां क्रमः भिन्नः भवितुम् अर्हति। यदि साक्षात् वाक्यरूपेण एव
श्लोके यानि पदानि सन्ति तानि वदामः चेत् प्रोज् इति वदामः खलु अन्वयरूपेण तस्य वाक्यरूपेण पुनर्रचना इति चिन्तयामः। तेषामेव वाक्यरूपेण पुनर्रचना इति अन्वयः इति चिन्तयितुं शक्नुमः। तदनन्तरं भावार्थः। भावार्थः इत्युक्ते यद्यपि श्लोके यानि पदानि सन्ति तस्य वाक्यरूपेण चिन्तनं कुर्मः तर्हि प्रायः अर्थः स्पष्टं भवति, कदाचित् स्पष्टः न भवति अर्थः। तर्हि भावार्थः इत्युक्ते अस्माभिः व्यवहारे ये शब्दाः वयं जानीमः तान् प्रयुज्य श्लोकस्य अन्वयस्य एव भावार्थः किं भवति इति वयं वदामः। भावार्थः अथवा तात्पर्यम् इत्यपि वदन्ति जनाः। तदनन्तरं निदर्शनम् इति एकः भागः अस्ति। निदर्शनम् इत्युक्ते तत्र निरूपणम् इति चिन्तयतु, केषांचित् अन्येषाम् अंशानां निरूपणं। तत्र के अंशाः इत्युक्ते व्याकरणम् इत्युक्ते किं भवितुम् अर्हति, तत्र समासः कः अस्ति पदानां, कृदन्ताः के सन्ति। कृदन्ताः इत्यस्य विषये वयं दीर्घतया न पठितवन्तः, किन्तु एकवारं द्रक्ष्यामः। कृदन्तः इति कृदन्ताः के सन्ति तेषां चिन्तनं। तथैव अन्यत् तद्धिताः इत्यपि विषयः अस्ति। तद्धिताः के, तद्धितान्ताः इत्येतेषां चिन्तनम्। अन्यः विषयः अस्ति छन्दः कः, अनुष्टुप्-छन्दः इति एकः प्रसिद्धः छन्दः। तथैव प्रसिद्धं छन्दः, तथैव बहूनि छन्दांसि सन्ति। किं वा छन्दः अस्ति इत्यस्य यदि परिचयं भवति चेत् तस्यापि अवलोकनम् इति अन्यः विषयः। तथैव अन्यः विषयः अपि अत्र वदति कोशः इत्युक्ते अस्मिन् श्लोके के नूतनाः शब्दाः आगताः तस्य एकवारं चिन्तनं। नो चेत् श्लोके यानि पदानि सन्ति, वदतु, प्रश्नः वा? प्रथमश्लोकं स्वीकुर्मः चेत् सर्वाणि पदानि अपि नूतनानि एव किल। द्वितीयश्लोके नूतनपदानि कानिचन सन्ति इति वयं चिन्तयामः। परन्तु प्रथमश्लोके सर्वाणि पदानि अपि नूतनपदानि एव वा? तथा न, भवती बहूनि पदानि तु जानन्ति एव खलु। तत्र नूतनानि कानि पदानि सन्ति, तानि पदानि अत्र प्रसिद्धाः केचन कोशाः सन्ति। तत्रत्य तेषां पदानां समानार्थाः अन्ये के अर्थाः सन्ति इत्यस्य एव अवलोकनं। तर्हि निदर्शनम् इत्यत्र ये विषयाः सन्ति सर्वेषाम् अस्माभिः परिचयः न जातः पूर्वं। यथा छन्दसः विषये वयं न पठितवन्तः खलु। अनुष्टुप् इत्येव छन्दः अस्ति इति प्रसिद्धं छन्दः। तस्य एकवारं चिन्तनं कर्तुं शक्नुमः। यतोहि अस्यां रचनायां तु सर्वे श्लोकाः अनुष्टुप् छन्दसि एव भवन्ति। तस्मात् कारणात् तस्य एकवारम् अवलोकनं कृत्वा अग्रे सर्तुं शक्नुमः। तर्हि व्याकरणस्य विषये कृदन्ताः तद्धितान्ताः इत्यस्य एषः अपि गभीरः विषयः। तद्धिताः इति वयं तद्धितशब्दाः इत्युक्ते किम् इत्यस्य अपि अस्माभिः दीर्घतया पठनं न कृतं पूर्वं। तर्हि समासस्य विषये किञ्चित् परिचयः भवतु इति मम अभिप्रायः अस्ति। दीर्घतया नो चेत् किं भवति, समासस्य विषये एव बहु चिन्तनम् आवश्यकं भवति। प्रायः स्थूलतया आपाततः समासः इत्युक्ते किं, के मुख्यभेदाः सन्ति इत्यस्य अपि अभिज्ञानम् अवगमनं भवति चेत् पर्याप्तम् इत्यस्मिन् स्तरे। अनन्तरं
यदा वयं पुनरेकवारं व्याकरणस्य अध्ययनम् करिष्यामः तस्मिन् समये चिन्तनं कुर्मः समासस्य विषये पठिष्यामः वा अन्यस्य कस्यचित् विषयस्य पठनं भवतु इति। तर्हि आहत्य पदच्छेदः वयं कर्तुं शक्नुमः, पदपरिचयः द्रक्ष्यामः, आकाङ्क्षा तु सुलभतया एव द्रष्टुं शक्नुमः, अन्वयः भावार्थः। निदर्शनम् इत्यत्र छन्दः तु सर्वत्र अनुष्टुप्छन्दः, कोशस्य विषये अपि चिन्ता मास्तु, व्याकरणविषये केवलं समासस्य विषये किमपि परिचयं भवतु इत्येव मम अभिप्रायः इत्यस्मिन् स्तरे। तर्हि एषा का प्रक्रिया इत्यस्य साक्षात् श्लोकं दृष्ट्वा द्रक्ष्यामः चेत् सर्वं स्पष्टमेव भवति। तर्हि इदानीं कश्चन प्रश्नः अस्ति वा? मासद्वयम् आवश्यकं वा महोदय? कति कक्षा आवश्यकं समासं? न समासस्य दीर्घतया पठनं न कुर्मः, किन्तु स्थूलतया के भेदाः इत्येव द्रक्ष्यामः। कति कक्षाः आवश्यकं? मम चिन्तनम् एकायां कक्षायां नो चेत् कक्षाद्वयमपि, तथापि मास्तु, यावत् आवश्यकं तावदेव द्रक्ष्यामः। तर्हि इदानीम् उदाहरणार्थं कक्षाद्वयं प्रायः पर्याप्तमिति मम चिन्तनम्। अस्तु, तर्हि अन्यः प्रश्नः अन्येषां केषाञ्चित्? सर्वं स्पष्टं वा? हा, विद्या महोदया अपि आगतवती खलु, उत्तमम्। तर्हि अत्र समासस्य विषये एकवारं द्रक्ष्यामः, साक्षात् श्लोकस्य एकवारम् आरम्भं कुर्मः, पठनं कुर्मः, अनन्तरं समासस्य विषये चिन्तनं भवतु। प्रथमः श्लोकः। सर्वे सज्जाः वा संक्षेपरामायणस्य पठनार्थम्? आम् आम् आम्। भवती तु सज्जा इति जानामि, अन्ये सर्वे सज्जाः वा? अहम् एकश्लोके रामायणं जानामि। एकश्लोकी रामायणम् इति वा? संक्षेपरामायणम्। अस्तु अस्तु, संक्षेपरामायणम् इति किम् इत्यस्य परिचयः अपि भवतु अनन्तरम्। इत्यपि वाल्मीकेः यत् रामायणम् अस्ति तत्र एव बालकाण्डे इति आगच्छति इति वदन्ति। कुत्र वा कस्य कस्मिन् प्रसङ्गे इति द्रक्ष्यामः अग्रे गत्वा। किन्तु एतस्मात् पठनात् पूर्वम् अन्यः कोऽपि प्रश्नः सन्धिविषये वा गतकक्षायां वयं पठितवन्तः तस्यापि पठनं भवतु प्रत्येकायां कक्षायां। प्रायः अस्माकं कक्षा सार्धघण्टां पर्यन्तम् अस्ति खलु, तत्र प्रायः अन्तिम 15 निमिषाः ये विषयाः वयं पूर्वे पठिताः तेषां विषये चर्चां कर्तुं शक्नुमः। अन्यः किमपि अभिप्रायः, प्रश्नः? अग्रे सरेम तर्हि। अस्तु अस्तु। So this is also by Valmiki Ramayana. This is also by Valmiki. आम् सत्यं, वाल्मीकि रामायणे एव बालकाण्डे संक्षेपरामायणम् इति कश्चन भागः। तर्हि आरम्भं कुर्मः। प्रथमः श्लोकः अस्ति इति कोऽपि पठतु अत्र। युबि महोदय पठतु प्रथमः श्लोकः, प्रथमं श्लोकम्। अस्ति वा युबि महोदय? युबि महोदय, you are in mute. Unmute करोतु। Okay. इदानीं श्रूयते।
पठतु महोदय अत्र कुत्र गतः तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं पप्रच्छ वाल्मीकिः मुनिर्पुङ्गवम्। बहु उत्तमं बहु उत्तमं। तर्हि एतानि पदानि अत्र अहं लिखामि वा एकवारं। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम्। श्लोकः किं भवति? कापी पेस्ट करते भवति वा? हाँ। निरतं कापी पेस्ट भवति वा न भवति न जानामि। तर्हि तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम्। वाग्विदां वरं नारदं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम्। वाल्मीकिर् केचित् रस्व मुनिर्पुङ्गवम् पुङ्गवम् इति अस्ति। पुङ्गवम् इति प्रथमः श्लोकः। तपस्वाध्याय अत्रापि किं भवति? तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम् इति प्रथमः श्लोकः। उच्चारणविषये किमपि कोऽपि प्रश्नः? अन्यः अपि एकवारम् उच्चारणं करोतु। शैलजा पेम्माराजु महोदय पठतु एकवारम्। एकनिमिषम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकि मुनिर्पुङ्गवम्। उत्तमं। वाल्मीकिर्मुनिर्पुङ्गवम्। पुङ्गवम् अत्र अन्ते मकार एव न तु पुङ्गवम्। जेके महोदय पठतु एकवारम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिप्रच्छ वाल्मीकि मुनिर्पुङ्गवम्। अत्र एतावत् विभजनमपि चिन्तयितुं शक्नुमः। प्रत्येके पादे अष्टवर्णाः संयुक्तवर्णाः इति चिन्तयितुं शक्नुमः। अनुष्टुप्छन्दः खलु अत्र। तर्हि तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम्। गुरुराज महोदय पठतु। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। उत्तमं। शैलजा महोदय, शङ्करी महोदय। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। उत्तमं। विद्या महोदय। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। उत्तमं। सुनीता महोदय।
तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। स्मिता महोदय। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। बहु उत्तमं, स्पष्टम् उच्चारणमस्ति सर्वेषां। बहु उत्तमं। तर्हि अत्र पदच्छेदस्य विषये चिन्तनं कुर्मः। कः करोति पदच्छेदस्य प्रयत्नः? युबि महोदय एकवारम्। अस्तु महोदय। हा। तपः योगः स्वाध्यायनिरतं। तपः, तर्हि अत्रैव लिखामि, तपः स्वाध्याय तपः स्वाध्याय निरतम्। अस्तु, निरतम् एतादृशं लेखनं करोमि। तर्हि अत्र विभजनं कुत्र अस्ति इति स्पष्टं भवेत्। निरतम् इति अन्ते मकारः। अग्रे तपस्वी वाग् विदां मकारं वरं। तर्हि अत्र हाइफन् इति यत्र लिखामि तत्र पदस्य छेदः नास्ति। परिपप्रच्छ केमिति वदतु शैलजा महोदय, वदतु अग्रे। नारदम् इति लिखामि, अत्र अन्ते मकारः अस्ति। परिपप्रच्छ इति वक्तुं शक्नुमः। तर्हि मम आशयः किमस्ति, कः अस्ति इत्यत्र यत्र साक्षात् पदस्य छेदः भवति तत्र इति हाइफन् इति न लिखामः। एकमेव पदे समस्तपदे एव तत्र एव बहूनि पदानि दृश्यन्ते, तत्र एव हाइफन् इति योजयामः। तर्हि इति समस्तपदं परि इति उपसर्गः इति वयं जानीमः। अस्तु। अग्रे जेके महोदय। भवती एव करोतु शैलजा महोदय। वाल्मीकिः दीर्घकिः मुनिपुङ्गवम्। उत्तमं। मुनिपुङ्गवम् इति पदच्छेदः। स्पष्टम्? अत्र पदच्छेदः भवति वाल्मीकिः मुनिपुङ्गवम्। अत्र हाइफन् न स्थापयामः। किमर्थम् इत्युक्ते अत्र साक्षात् सन्धिः भवति। अत्र मुनिपुङ्गवम् इत्यत्रापि सन्धिः भवेत् पदनिर्माणावसरे। यदा समासः भवति तस्मिन् अवसरे कश्चन सन्धिः तत्रापि भवतु, किन्तु श्लोके यत् पदमस्ति तत्र सन्धिविच्छेदं कृत्वा न लेखितुं शक्नुमः इति वयं जानीमः एव। सः एव विषयः। अस्तु। that Bhagvidam becomes Vakvidam, right? Not a Ga. किन्तु समस्तपदमत्र, अत्र वाग्विदाम् इति समस्तपदम्। तस्य पदस्य निर्माणावसरे तत्सर्वं कार्यं भवति। यत् भवति अत्र सूचयति इदानीं वाक् इति प्रायः मूलपदं, तस्य सन्धिं भूत्वा वाग् इति अभवत्, तत्सर्वं सत्यं। किन्तु सा प्रक्रिया वाग् विदाम् इत्यस्य पदस्य निर्माणावसरे श्लोके साक्षात् पृथक्तया लेखितुं न शक्नुमः। स्पष्टं? तथैव अत्रापि तपस्वाध्यायनिरतम् इति तपः स्वाध्यायः निरतम् इति भिन्नानि पदानि न सन्ति श्लोके। अस्तु, तर्हि पदपरिचयः इत्युक्ते किं भवतु? अत्र प्रत्येकस्य पदस्य कः वा अर्थः इति द्रक्ष्यामः।
प्रथमं पदं किं तपस्वाध्यायनिरतम् इति। तर्हि अत्र आरम्भे पदपरिचयः इत्यत्र व्याकरणदृष्ट्या एव तत् पदं किम् अस्ति, तस्य लिङ्गः कः, वचनं किं, कीदृशं पदम् इत्यस्य एव चिन्तनम्। उदाहरणार्थम् अत्र तपस्वाध्यायनिरतम् इति कीदृशं पदं, समस्तपदम् इति प्रथमविषयः, एतत् समस्तपदम्। तदनन्तरं किं वक्तुं शक्नुमः इत्यस्य पदस्य विषये, अन्तिमपदस्य एकनिमिषम् अहं वदामि किं किं के अंशाः अत्र भवतु इत्युक्ते यदि समस्तपदम् इति नामपदमस्ति चेत् तत्र अन्ते कः वर्णः, उदाहरणार्थम् एतत् पदम् अन्ते कः वर्णः इति चिन्तयित्वा किमपि वक्तुं शक्नुमः। महोदय तथैव एकनिमिषं महोदय, एकनिमिषं, तस्य लिङ्गः कः, लिङ्गः कः इत्यपि प्रष्टुं शक्नुमः। अनन्तरं वचनं किम्, अन्यः प्रश्नः। तथैव विभक्ति का, तस्मात् पूर्वम् अत्र किमपि क्रमः दत्तमस्ति, विभक्तिः का इति अन्यः। यतोहि एतत् पदं नामपदमस्ति, तस्मात् कारणात्। यदि क्रियापदमस्ति चेत् अन्ये प्रश्नाः ते के इति यदा वयं कस्यचित् क्रियापदस्य विषये चर्चां कुर्मः तदानीं द्रक्ष्यामः। वदतु महोदय, शङ्करी महोदय, कः प्रश्नः? अहं चिन्तितवती समस्तपदं सर्वदा नामपदमेव भवेत् इति। सत्यं सत्यं। तर्हि समस्तमस्ति वा नास्ति इत्यपि वयं वक्तुं शक्नुमः। अत्र एतत् पदं दृष्ट्वा वयं वक्तुं शक्नुमः एतत् समस्तपदम् इति। तर्हि एतेषां प्रश्नानां विषये कश्चन सन्देहः अस्ति वा? अन्ते कः वर्णः? वदतु महोदय, समस्तपदम् इस् दट्, what does that stand, what does it mean? Compound word. It's a samas? Compound word, like there are multiple parts of this word, right? And this word itself is a compound word. Therefore, it is samastapadam. Like if you take naradam, right? It's a single word. Like varam is a single word. Single word as in simple word. Whereas there are some words that are compound words. When the word was formed, there are multiple parts of it. But we cannot separate them in the shloka itself. Right? That's a samastapadam. Etat bhavan jananti eva. महोदय एतत् चिन्तयामः वा सम्यक् वा सन्धिः विना एतत् नामपदं योजयामः तत् समस्तपदम् इति? सत्यं सत्यं, तत्र सन्धि विच्छेदं न कर्तुं शक्नुमः. So that happens in shloka only? When the word was created, right, at that time sandhi might have happened. But when the word is used in the shloka, at that after that we cannot split that word and put it in separate form. Okay. Like I have quoted, or purvamapi aham udaharanam uktavan khalu, chakrapani. Satyam, chakrapanihi gacchati. तत्र चक्रं पाणौ यस्य सः चक्रपाणिः, चक्रः पाणौ यस्य सः चक्रपाणिः. चक्र इज व्हील, राइट? पाणिः इत्युक्ते हस्तः. चक्रः पाणौ यस्य सः चक्रपाणिः, विष्णु भगवान्. तत्र चक्रः पाणिः गच्छति इति वक्तुं न शक्नुमः. चक्रपाणिः गच्छति. Because the meaning will be lost. सत्यं. भूपतिः, भूपतिः गच्छति. भूपतिः इत्युक्ते किम्? भूम्याः पतिः इति चिन्तयतु. भूमिः अस्ति, भूम्याः पतिः, भूपतिः. तर्हि भू गच्छति, पतिः गच्छति इति वक्तुं न शक्नुमः. तथैव सर्वत्र. Is that analogous to samas? Same, samas in same. समासः भवति, तस्मात् कारणात् समस्तपदम्. Okay.
Got it. तावदेव आम् Ah. आम् समासः यत्र भवति तत्र काचित् प्रक्रिया अस्ति तां प्रक्रियाम् अनुसृत्य यत् पदम् अस्माभिः उत्पादितं तत् समस्तपदं तावदेव तत्र न कोऽपि भिन्नविषयः स्पष्टम् धन्यवादः। तर्हि अन्ते कः वर्णः इति प्रश्नः तस्य कः वा अर्थः इत्युक्ते यत्किमपि पदमस्ति तत् पदस्य प्रातिपदिकं किम् इति चिन्तयित्वा तस्य प्रातिपदिकस्य अन्ते कः वर्णः इत्यस्य चिन्तनम् अन्ते यदि स्वरः अस्ति चेत् कः स्वरः इत्यस्य अवगमनम् अन्ते व्यञ्जनम् अस्ति चेत् कः वा व्यञ्जनम् इति चिन्तनं तत् चिन्तयित्वा कीदृशं पदम् इति वक्तुं शक्नुमः अत्रैव द्रक्ष्यामः तपस्वाध्यायनिरतम् इति पदम् इत्यस्य पदस्य अन्ते कः वर्णः निरतम वर्णः कः पदस्य अन्ते मकार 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 किन्तु एतत् पदम् अत्र श्लोके साक्षात् कस्यां विभक्त्याम् आगच्छति द्वितीयविभक्त्यन्तं पदमेतं तस्य मूलरूपं किं प्रातिपदिकं किं निरतः उत्तमं तपस्वाध्यायनिरतः तर्हि तस्य प्रातिपदिकं किं मूलरूपं निरतः इति न प्रथमा विभक्ति एकवचनरूपं निरतः तपस्वाध्यायनिरतः तस्य मूलरूपं प्रातिपदिकं किं निरत रामवत् उत्तमं तपस्वाध्यायनिरत तर्हि अन्तिमवर्णः कः अकारः अकारः तर्हि एतत् पदं कीदृशः अकारान्तः स्पष्टम् अकारान्तः शब्दः अकारान्तं पदं किमपि वक्तुं शक्नुमः पदमस्ति इत्यस्मात् कारणात् अकारान्तम् इति लिखन्तु यद्यपि पदः लिङ्गः एतत् स्पष्टं वा अकारान्तः शब्दः अकारान्तः पदम् अकारान्तम् तदनन्तरं लिङ्गः कः नपुंसकलिङ्गं किमर्थं रामः पुल्लिङ्गं रामवत् पुल्लिङ्ग न तस्मात् पूर्वं श्लोकस्य एकवारं स्थूलतया अर्थः अपि अस्माभिः ज्ञातव्यः तर्हि तत्र पश्यन्तु तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम् तपस्वी वाल्मीकिः नारदं मुनिपुङ्गवं वाग्विदां वरं तपस्वाध्यायनिरतं परिपप्रच्छ इत्युक्ते पृष्टवान् इत्येव चिन्तयतु इदानीं लिट् लकाररूपम् अस्ति तु लिट् इति तस्य वयं दीर्घतया अध्ययनं न कृतवन्तः तर्हि पूर्वस्मिन् काले अपरोक्ष भूतकाले कस्मिंश्चित् समये एतं प्रश्नं वाल्मीकिः पृष्टवान् इति अर्थः परिपप्रच्छ इत्युक्ते पृष्टवान् इति चिन्तयतु तर्हि श्लोके साक्षात् कः पृष्टवान् वाल्मीकिः कीदृशः वाल्मीकिः तपस्वी किमर्थं श्लोके अन्ये प्रथमा विभक्त्यां कानि पदानि सन्ति तपस्वी एव अन्यानि पदानि द्वितीया विभक्त्यन्तम् इति दृश्यन्ते निरतं वाग्विदां वरं नारदं मुनिपुङ्गवं तर्हि एतानि पदानि नारदस्य विशेषणानि नारदः इति विशेष्यः अन्यानि पदानि विशेषणानि तर्हि तपस्वी इति प्रथमा विभक्त्यन्तं पदं वाल्मीकिः इति प्रथमा विभक्त्यन्तं पदं पदद्वयमेव प्रथमा विभक्तौ दृश्यते अत्र दृश्यते तर्हि इत्यस्य पदस्य तपस्वाध्यायनिरतम् इति पदं श्लोके केन अन्वेति नारदमित्येन इत्यस्य सम्बन्धः तर्हि नारदः इत्यस्य यः लिङ्गः सः एव तपस्वाध्यायनिरतम् इत्यस्य अपि द्वितीया एकवचन विभक्तिः का द्वितीया उत्तमं द्वितीया लिङ्गः कः पुंलिङ्गः महोदय भवान् लिखितवान् अन्ते कः वर्णः इति पुल्लिङ्गे अस्ति अतः अकारान्तः इति वक्तव्यं वा
पुंलिङ्ग प्रश्नः अस्ति अन्ते कः वर्णः हा इति चिन्तयित्वा कीदृशं पदम् इति लिखतु ओ अकारान्तः इति न अकारान्तम् अकारान्तं पदम् अकारान्तः वर्णः अकारान्तः शब्दः अकारान्तः कः अकारः यस्य अन्ते सः अकारान्त इत्युक्ते किम् अकारः यस्य अकारः अन्तः अन्ते यस्य सः तत्तु निरत परन्तु प्रश्नः अस्ति अन्ते कः वर्णः उत्तरमस्ति अकारान्तः शब्दः न न न अस्य साक्षात् उत्तरं तु अकारः एव इति उत्तरं भवति अन्ते कः वर्णः अकारः कः वर्णः वर्णः अकारः अकारः हा तावदेव तर्हि अत्र मम चिन्तनं किम् अस्ति अत्र अकारान्तम् इति लिखन्तु सर्वे कीदृशं पदम् इति प्रश्नः एतस्य चिन्तनमेव भवतु अन्ते कः वर्णः इति चिन्तयित्वा अकारान्तम् अस्ति वा हलन्तं किमपि अन्ते भवतु तत् चिन्तयित्वा एतादृशं लेखनं भवतु इति स्पष्टं वा आम् आम् लिङ्गः कः पुल्लिङ्गः तर्हि पदस्य विषये लिखामः तर्हि कथं लिखामः पुल्लिङ्गपदम् विभक्तिः चिन्तयित्वा कथं लिखामः द्वितीयविभक्ति द्वितीयान्तं पदम् द्वितीयान्तं हा वचनं किम् इति चिन्तयित्वा कथं लिखामः किमस्ति वचनमत्र एकवचनान्तम् एकवचनान्तं पदम् आम् अत्र विभक्तिः तर्हि यथा भवती उक्तवती तदेव लिखामि चेत् लिखामि अकारः अन्ते वर्णः लिङ्गः पुल्लिङ्गः विभक्तिः द्वितीया वचनं किम् एकवचनम् एतत् चिन्तयित्वा पदस्य विषये एक एव लिखामः तर्हि कथं लिखामः अकारान्त पुल्लिङ्गः द्वितीया विभक्तिः अकारान्त इति प्रथमम् अनन्तरं किम् पुंलिङ्ग पुंलिङ्ग क्षम्यताम् लिङ्ग द्वितीयवचनं भवान् द्वितीया अस्ति तदपि द्वितीयान्त आम् द्वितीयान्त एकवचनान्त पदम् इति लिखितुं शक्नुमः पदस्य विषये कीदृशं पदम् अकारान्त पुल्लिङ्ग द्वितीयान्त एकवचनान्त पदम् स्पष्टं वा तर्हि एतादृशं लेखनमपि भवेत् चेदपि पर्याप्तम् अकारः पुल्लिङ्गः अकारान्त नो चेत् अकारः पुल्लिङ्ग द्वितीयाविभक्त्यन्तम् एकवचनान्तं पदम् द्वितीयाविभक्त्यान्त इत्यपि लिखितुं शक्नुमः द्वितीया विभक्त्यन्त द्वितीयाविभक्ति अन्ते द्वितीयाविभक्त्यन्त एकवचनम् अन्ते एकवचनान्त पुंलिङ्ग तु साक्षात् विशेषणरूपेण आगन्तुं शक्नोति एतत् पदपरिचयः स्पष्टं वा तर्हि एतस्य लेखनं कथं भवितुम् अर्हति अकारः पुंलिङ्गः द्वितीया एक इत्येव इत्यपि लिखन्ति चेदपि पर्याप्तम् अ इत्युक्ते अकारान्त पुल्लिङ्गः द्वितीया विभक्त्यन्तम् एकवचनम् इति कन्वेन्शन् शार्ट् फार्म् प्रत्याहारः न परन्तु किम् अस्ति अत्र किमपि नास्ति अस्माकं कन्वेन्शन् एव इति चिन्तयतु व्याकरणदृष्ट्या किमपि नास्ति तर्हि एतादृशं लेखनं भवतु स्पष्टं वा हा तर्हि द्वितीयं पदं किम् अत्र तपस्वी हा तर्हि अग्रे शैलजा अपि महाराज महोदय वदतु एतत् ये प्रश्नाः अत्र सन्ति तत् चिन्तयित्वा किं किं वक्तुं शक्नुमः अन्ते कः वर्णः ईकारान्त
न महोदय, आरम्भं चिन्तयतु। तपस्वी इति तस्य का विभक्तिः इति सर्वं चिन्तयित्वा तस्य प्रातिपदिकं किम् इति आरम्भे चिन्तयतु। प्रातिपदिके अन्तिमः कः वर्णः? हा, तपस्विन्। उत्तमं। तर्हि किं भवति अत्र? नकारान्त। उत्तमम्। अन्ते कः वर्णः? नकारः। उत्तमं। तर्हि किं लिखामि अत्र? न इत्येव लिखामि। न नकारः पुल्लिङ्गः। पुल्लिङ्ग तपस्वी। तर्हि पुम् इत्येव लिखामि। विभक्तिः प्रथमा। तर्हि प्र इत्येव लिखामि। अनन्तरं एकवचनं तावदेव इत्येव लेखनं। स्पष्टं? तर्हि अग्रे भवती एव वदतु अग्रिमस्य पदस्य। वाग्विदाम्। वाग्विदाम् इति पदमस्ति खलु? वाग्विदाम्। यद्यपि पदच्छेदं कृतं तदा वाग्विदाम् इति लिखितमस्ति, तर्हि समस्तपदमस्ति, तस्मात् कारणात् वाग्विदाम् इत्यपि लिखामि चेत् न कोऽपि। पदच्छेदनं कृत्वा पदच्छेदनं भवति वा अत्र इति प्रश्नः। वाक् पदच्छेदनम् इत्युक्ते काम्पोसिट् वर्ड्, समस्तपदमस्ति एतत्। समस्तपदं। तर्हि पदच्छेदं न कुर्मः अत्र। वाग्विदां द्वितीया विभक्ति अस्ति। वाग्विदाम् इति अत्र अन्ते कः वर्णः? मकारः। विभक्त्यन्तं। तर्हि तस्य प्रातिपदिकं किम् इति चिन्तनम्। तर्हि प्रातिपदिकस्य चिन्तनं भूत्वा तत्र कः वर्णः? किं भवति तत्र? तर्हि एकं कार्यं करोतु। यत्र कुत्रापि एतादृशं पदमस्ति खलु, तत्र आरम्भे समस्तं तथैव तस्य प्रातिपदिकं किम् इति लिखिष्यामः। अत्र तपस्वी इत्यत्र किम् अस्ति प्रातिपदिकं? तपस्विन्। तर्हि प्राति इति लिखामि। तपस्विन्। अत्र रस्वैकारः। अत्र किम् अस्ति प्रातिपदिकं? महोदय, प्राति इति कीदृशं पदम्? एतत् संज्ञा एव प्रातिपदिकम् इत्येव चिन्तयतु। प्रातिपदिकम् इत्यस्य का व्युत्पत्तिः इत्यस्य चिन्ता मास्तु इदानीं। प्रातिपदिकम् इति मूलरूपम् इति अर्थः। तर्हि अत्र किं प्रातिपदिकं? निरतः। न प्रातिपदिकं निरत। अल्पप्राणः। तर्हि वाग्विदाम् इति समस्तपदं तस्य प्रातिपदिकं किम्? वाग्विद् इति अस्ति। वाग्विद्। तस्य द्वितीयान्तं वाग्विदाम् इति भवति। कथं वा इति द्रक्ष्यामः। किन्तु वाग्विद् इति प्रातिपदिकम्। एतद् ज्ञात्वा किं किं वक्तुं शक्नुमः? अन्ते कः वर्णः इति चिन्तयित्वा। दकारान्त। अन्ते दकार एव अस्ति खलु प्रातिपदिकम्। अग्रे लिङ्गः नपुंसक। वाग्विदाम् इति पुल्लिङ्ग एव। श्लोके किमर्थम् आगतम् एतत् पदं? नारदस्य विशेषणं। पुल्लिङ्गः। विभक्तिः एकवचन। विभक्तिः द्वितीया। उत्तमं। विभक्तिः द्वितीया। वचनं एकवचनं। तावदेव। उत्तमम्। अग्रिमं पदं महोदय, वदतु। सुहृद द्वितीय एकवचनं सुहृदम्। सत्यं। तर्हि वाग्विदम् इत्यस्य वाग्विदाम् इति अस्ति। किमर्थम् इति द्रक्ष्यामः।
ओहो अत्र आमामामां क्षम्यतां क्षम्यतां भवती सत्यम् उक्तवती अत्र सुरदां भवति तथैव अत्र षष्ठी बहुवचन एतद् विशेषणं नास्ति सत्यं सत्यं वाग्विदां वरम् इति अस्ति मया भ्रमः जातः क्षम्यताम् अत्र वाग्विदां वरं ये वाग्विदः सन्ति तेषां वरं निर्धारणषष्ठी इति किमपि अस्ति निर्धारणषष्ठी इत्युक्ते यदि बालकानां कोऽपि उत्तमः अस्ति चेत् बालकानाम् उत्तमः पाण्डवानां धनञ्जय इति अस्ति खलु बहुवारम् आगच्छति दशमोऽध्याये वाग्विदां वरं वरः इत्युक्ते उत्तमः एक्सलेण्ट् आफ् होम् ये वाग्विदः तेषां वरं महोदय should be षष्ठी बहुवचन सत्यं सत्यं मया एव भ्रमः जातः अत्र न तु द्वितीया एकवचनम् इति अस्ति षष्ठी बहुवचनं षष्ठी बहुवचनम् एतद् विशेषणं नास्ति षष्ठ्यन्तं पदमेव अर्थः स्पष्टः वा वाग्विदां वरम् अस्तु हा अग्रिमं पदमस्ति वरम् एतत् पदं समस्तमस्ति वा नास्ति हा तर्हि प्रातिपदिकं किम् अत्र हा किं पुनरेकवारं वदतु भवती वर् अस्ति वा इति लिखामः चेत् कथं भवति तस्य उच्चारणं वर तावदेव उत्तमं तर्हि अत्र अन्तिमः वर्णः मकारः अकारान्त पुल्लिङ्ग विभक्तिः वरमित्यस्य विभक्तिः द्वितीया विभक्ति एकवचनं द्वितीया विभक्ति एकवचनं बहु उत्तमं तावदेव हा अग्रिमं जेके महोदय नारदं परिपप्रच्छ इति तेषां वदतु अत्र लिखामि अहं नारदं परिपप्रच्छ हा नारदम् इत्यस्य प्रातिपदिकं किम् किम् एकवारं वदतु नारद एतावत् वा नारद रामः इत्यस्य प्रातिपदिकं राम नारदः इति प्रथमाविभक्त्यन्तं रूपम् अस्ति चेत् तस्य प्रातिपदिकं नारद यथा लिखितं तथैव उच्चारणं खलु नारद नारद हा तर्हि कीदृशं पदम् अन्तिमवर्ण अकारान्त पुल्लिङ्ग द्वितीय एकवचनम् उत्तमं परिपप्रच्छ अत्र किं भवति इति क्रियापदं तस्य विषये अन्ये प्रश्नाः तत्र के प्रश्नाः तर्हि धातुः कः इति प्रश्नः उपसर्गः अस्ति चेत् उपसर्गः कः इति प्रश्नः अनन्तरं प्रयोगः कः प्रयोगः इत्युक्ते किं कर्तरि वा कर्मणि वा भावे वा इति प्रयोगः खलु बालकः ग्रन्थं पठति कीदृशः प्रयोगः कर्तरि हा यदि बालकेन ग्रन्थः पठ्यते कर्मणि हा यदि बालकेन हस्यते कीदृशः प्रयोगः कर्मणि तत्र कर्म नास्ति तस्मात् कारणात् भावे प्रयोगः बालकः हसति कर्तरि प्रयोगः बालकः हसति किन्तु बालकेन हस्यते अत्र कर्मपदं नास्त्येव अकर्मक धातुः तस्मात् कारणात् तत्र भावे प्रयोगः स्मरन्ति वा सर्वे कर्तरि कर्मणि भावे एते प्रयोगाः आम् तर्हि अत्र कः प्रयोगः कर्तरि
हा अनन्तरं प्रश्नः भवति लकारः कः लकारः कः इति अन्यः प्रश्नः तदनन्तरं लकार एकवारं जानीमः चेत् तस्य पुरुषः वचनं पुरुषः कः अनन्तरं वचनं किं तावदेव वा पुरुषः वचनम् अन्यत् किमपि अस्ति आम् तावदेव प्रपु इति किं दत्तमस्ति प्रच् धातु परि उपसर्गः अत्र किं भवति परि उपसर्गयुक्तः परि उपसर्ग कथं वदामः इत्युक्ते परि उपसर्ग युक्त कः धातुः प्रच्छ इति धातुः प्रच्छ इति धातुः न तु केवलं प्रच्छ इत्येव धातुः मम स्मरणं प्रच्छ अस्ति वा प्रच्छ अस्ति पृष्टतु एकवारं No, prach only. That's not prach. द्रक्ष्यामः महाप्राण चकारस्य हलन्त्यं हलन्त्य प्रच्छ एव अस्ति वा प्रच्छान्यप्सायां तर्हि यस्य इत्संज्ञां भूत्वा प्रच्छ एव उत्तमं न तु प्रच्छ एव प्रच्छ एतादृशं परि उपसर्गयुक्त प्रच्छ धातुः लकारः कः प्रयोगः कः अत्र लिट् लकारः आम् प्रयोगः कर्तरि लकारः लिट् लकारः प्रथमपुरुष एकवचनं लेट् न लिट् एव लिट् पुरुषः प्रथमपुरुष एकवचनं प्रथम पुरुषः आम् वचनम् एकवचनम् आम् तावदेव तर्हि एतत् भवान् एकवारं लेट् लकारस्य उदाहरणं यदा कदापि वदतु कथं भवेत् इति लेट् लकारः बहु लेट् आगच्छति कदापि बहुवारम् उपयोगं नास्ति तस्य तर्हि क्षम्यतां वदामि तस्यापि Similar to lot. न तर्हि चिन्तनं कुर्मः तस्य अनन्तरमेव तर्हि एतत् स्पष्टं वा परि उपसर्गयुक्त प्रच्छ धातुः कर्तरि प्रयोगः लिट् लकारः प्रथमः पुरुषः एकवचनं तदनन्तरं गुरुमहोदय अग्रिमस्य वदतु प्रत्ययः नास्ति आवश्यकं वा महोदय प्रत्ययः कः इति विभक्ति पुरुषः वचनं लकारः पुरुषः वचनं तावदेव प्रत्ययः अपि न आवश्यकं प्रत्यय तु लकारमनुसृत्य एव भवति खलु परन्तु एवं लिखामः चेत् तर्हि स्मारणार्थं न तत्र बहवः विषयाः भवन्ति खलु कस्मिन् गणे आगच्छति धातुः विकरणप्रत्ययः कः धातोः परिवर्तनं किम् एतत् सर्वं चिन्तनीयं तद् इदानीमेव मास्तु वाल्मीकिः अत्र इकारान्त पुल्लिङ्ग तर्हि किं वक्तुं शक्नुमः इकारान्त एव इकारान्त इ पुल्लिङ्ग पु प्रथमा विभक्ति एकवचनं तर्हि तस्मात् पूर्णं प्रातिपदिकं वाल्मीकि एतावदेव
स्पष्टं मुनिपुङ्गवम् मुनिपुङ्गवम् प्रातिपदिकं मुनिपुङ्गवः मुनिपुङ्गव मुनिपुङ्गव तर्हि प्रथमा विभक्त्यन्तं रूपं मुनिपुङ्गवः उत्तमं तर्हि अत्र किं किं भवति सकारान्त पुल्लिङ्ग भवति द्वितीया विभक्ति एकवचनं समस्तपदमस्ति प्रथमा विभक्ति द्वितीया विभक्ति क्षम्यतां द्वितीया विभक्ति एकवचनं द्वितीया विभक्ति एकवचनं पदमस्ति समस्तपदं मुनिपुङ्गवम् इति पुङ्गवः इत्युक्ते किम् श्रेष्ठः वा श्रेष्ठः एव श्रेष्ठः मुनीनां श्रेष्ठः मुनिपुङ्गवः किं दत्तमस्ति अत्र पुङ्गव चीफ ऑफ एमिनेंट बेस्ट मोस्ट एमिनेंट न तु आदिकविः इति न एमिनेंट बेस्ट श्रेष्ठ इत्येव श्रेष्ठः मुनीनां श्रेष्ठः तर्हि इति किम् अभवत् एतावत्पर्यन्तं पदपरिचयः पदानां परिचयः अभवत् तदनन्तरं किम् आकाङ्क्षा आकाङ्क्षा इत्युक्ते किम् तर्हि तत्र क्रियापदं किम् इत्यत्र आरभ्य किमस्ति क्रियापदम् अत्र परिपप्रच्छ इति प्रथमं सोपानम् एतत् चिन्तयित्वा अस्माभिः प्रश्नाः प्रष्टव्याः तर्हि अत्र अग्रे कः अस्ति विद्यामहोदय एकवारं करोतु प्रयत्नं के प्रश्नाः भवितुम् अर्हन्ति अत्र परिपप्रच्छ इत्यत्र आरभ्य किं कः परिपप्रच्छः इति प्रथमः तर्हि तस्य उत्तरं किं भवेत् वाल्मीकिः उत्तमम् उत्तमं तर्हि तस्य उत्तरं भवति वाल्मीकिः परिपप्रच्छ तर्हि यत् प्रथमस्य प्रश्नस्य यत् उत्तरमस्ति तदेव अत्र स्थापयित्वा प्रश्नरूपेण अन्यत् किमपि अत्र योजनीयं भवति इति आकाङ्क्षा प्रक्रिया परिपप्रच्छ इति दत्तमस्ति तदेव पदमत्र स्थापयित्वा तत्र कः इत्यस्य पदस्य योजनेन अन्यः प्रश्नः उदेति अत्र तस्य द्वितीयस्य प्रश्नस्य उत्तरमस्ति वाल्मीकिः परिपप्रच्छ इति उत्तरं तर्हि एतस्मिन् उत्तरे यानि पदानि सन्ति तानि पदानि एव अत्र स्थापयित्वा अत्र अन्यः कोऽपि प्रश्नवाचकशब्दः चिन्तयामः तं योजयित्वा प्रश्नः उदेति तर्हि कः वा प्रश्नवाचकशब्दः अत्र किं परिपप्रच्छ न तस्मात् पूर्वं विशेषणविशेष्यभावः इति चिन्तयामः श्लोके पश्यन्तु कीदृशः वाल्मीकिः उत्तमम् उत्तमं तावदेव प्रश्नः भवति एतत् मार्जयामि वा अत्र वा अस्तु तर्हि लिखामि कीदृशः वाल्मीकिः परिपप्रच्छ इति प्रश्नः तस्य उत्तरं किम् मुनिर्पुङ्गवः वाल्मीकिः परिपप्रच्छ न तथा न अत्र पश्यन्तु वाल्मीकिः तपस्वी वाल्मीकिः वाल्मीकेः विशेषणं किं श्लोके तपस्वी तर्हि अत्र उत्तरं किं भवति तपस्वी वाल्मीकिः परिपप्रच्छ तपस्वी न तु तपस्विः तपस्वी वाल्मीकिः परिपप्रच्छ इति उत्तरं स्पष्टम् अत्र तपस्वी वाल्मीकिः तपस्विन् वाल्मीकि इति प्रातिपदिकपदे तर्हि इदानीं किम् एतानि पदानि अत्र योजयित्वा तस्य प्रश्नः कथं वा भवेत् इति चिन्तनं किं पृच्छामः इदानीं किं परिपृच्छ तर्हि अत्र किं भवति तपस्वी वाल्मीकिः कां वा
कां वाक्यं कां किं सूचयति? काम् इत्युक्ते द्वितीयविभक्ति काः कां किं कां नारदं परिपृच्छ न, काम् इति प्रश्नवाचकः शब्दः कं लिङ्गं सूचयति? स्त्रीलिङ्गं स्त्रीलिङ्गं सत्यं। तर्हि अत्र नारदः कं प्रष्टव्यः। कः प्रष्टव्यः अत्र? कं वाल्मीकिः न न, कः प्रष्टव्यः? नारदः नारदः प्रष्टव्यः। हम्म, तर्हि यः प्रष्टव्यः तस्य लिङ्गः कः? कं आम्, पुल्लिङ्गपदम् उत्तमम् उत्तमं, तावदेव भवती जानाति। आम्, कं परिप्रप्रच्छ इति भवति चेत् तस्य उत्तरं किम् इदानीं? नारदं परिप्रप्रच्छ तस्य वाल्मीकिः नारदं परिपप्रच्छ। इदानीं किम्? किं कीदृशः नारदः वाल्मीकिः तपस्वी वाल्मीकिः परिप्रच्छ। तर्हि प्रश्नः किं भवति? तपस्वी वाल्मीकिः नारदं परिपप्रच्छ। प्रश्नवाचकशब्दः कः अत्र? कीदृशः वा? उपरि अपि तपस्वी वाल्मीकिः कीदृशः इति? कीदृशः भवितुम् अर्हति वा? इत्यस्य का विभक्तिः? वदतु महोदय, प्रश्नः वदतु पुनरेकवारं। कीदृशः इत्येव लिखामि चेत् अस्य प्रश्नस्य कः अर्थः? कीदृशः तपस्वी वाल्मीकिः इति भवति खलु? कीदृशम्? आम्, तावदेव। कीदृशं नारदं? तर्हि इत्यस्य प्रश्नस्य उत्तरे बहूनि विशेषणानि आगन्तुं शक्नुवन्ति। युबि महोदय किमपि प्रष्टुम् इष्टवान् भवान्? आम् महोदय, तपस्वी वाल्मीकिः अग्रे विशेषणम् अस्ति वाग्विदां वरम्। आम्, वाग्विदां वरम् इति चिन्तयतु। तत्र वरम् इत्यस्य का विभक्तिः? अत्र वरम् इत्यस्य का विभक्तिः? युबि महोदय वदतु। द्वितीय एकवचनं। हा, तर्हि द्वितीयान्तं पदं किम् श्लोके? नारदम्। नारदम् इत्यस्य विशेषणं वाग्विदां वरं नारदम्। अस्तु महोदय। हा, तर्हि वरम् इति नारदस्य एव विशेषणं। तस्मात् कारणात् अत्र नागच्छति। प्रथमाविभक्त्यन्तं पदानि कानि अत्र? तपस्वी वाल्मीकिः। महोदय, भवान् पूर्वम् उक्तवान् षष्टिः कीदृशषष्टिः? निर्धारणषष्टिः। आमां, निर्धारणषष्टिः इत्युक्ते कस्य गणः अस्ति, समूहः अस्ति चेत् तस्मिन् समूहे अन्यतमः कश्चन विशेषः अस्ति चेत् तस्य निर्धारणं कथं भवति इति प्रश्नः। संज्ञा एव अहं न। षष्ठेः एकः प्रकारः निर्धारणषष्टिः। हा, तर्हि वाल्मीकिः कीदृशं नारदं परिपप्रच्छ? अत्र किं किं वदामः? अत्र वाग्विदां वरम्। एकमेव चिन्तयतु किमपि। अत्र तु बहूनि विशेषणानि सन्ति। तपस्वाध्यायनिरतम् इति गृह्णामः। तर्हि अत्र किं भवति? नारदं तस्य पूर्वं तपस्वाध्यायनिरतम् इति आगन्तुं शक्नोति। क्रमेण गच्छामः वा? प्रथमः श्लोकः अस्ति इत्यस्मात् कारणात् शनैः शनैः गच्छामः, अनन्तरं तत्र वेगेन गन्तुं शक्नुमः इति भवति। तर्हि इदानीं किं प्रश्नः? न, परन्तु एतत् सर्वं नारदस्य एव किल? सत्यं। तर्हि अन्यानि विशेषणानि अपि उत्तरे आगच्छेयुः इति अस्माकम् आकाङ्क्षा तु अस्ति। तर्हि तस्याम् आकाङ्क्षायां कीदृशः प्रश्नः भवितुम् अर्हति? इदानीं किं पृच्छामः? येन कारणेन अन्यानि विशेषणानि अपि उत्तरे योजयितुं शक्नुमः।
अत्र प्रयोक्तुं शक्नुमः। प्रश्नं वक्तुं शक्नुमः। किं प्रश्नः, कः प्रश्नः भवतः अत्र? कीदृशं नारदं पुनः आम्, तावदेव। पुनश्च अस्तु तावदेव, तत्र किमपि नास्ति विशेष। पुनश्च इति दत्तमस्ति अत्र पुस्तके अपि। तपस्वी वाल्मीकिः पुनश्च कीदृशं कीदृशं तर्हि तत्र अन्यानि विशेषणानि आगन्तुं शक्नोति। तर्हि एतत् सर्वं आहत्य अत्र भवितुम् अर्हति। तपस्वाध्यायनिरतं वाग्विदाम्बरं पुङ्गवम्। आम्, तर्हि तावदेव। वाग्विदाम्बरं मुनिपुङ्गवम् एतत् सर्वम् अत्र भवति। तपस्वाध्यायनिरतं वाग्विदाम्बरं मुनि पुङ्गवं नारदं। तर्हि अत्र वाक्ये तु साक्षात् सन्धिः करणीया। अत्र एकस्मिन् प्रश्ने एव कीदृशः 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 इति शार्ट्कट् न कर्तुं शक्नुमः। कर्तुं शक्नुमः। तर्हि प्रायः एतादृशी प्रक्रिया अस्ति इत्येव चिन्तनं। विस्तरेण। तर्हि अत्र निरतम् इत्यत्र उत्तरमस्ति इत्यस्मात् कारणात् अनुस्वारः। तथैव अत्रापि निरतं वाग्विदां सत्यं वरम् इति। तथैव मुनिपुङ्गवम् इति उत्तरं भवति। सर्वेषां पदानाम् अत्र योजना अभवत् वा? तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। दृष्ट्वा एव वदति भवति वा स्मरणे? एतत् संक्षेपरामायणं गतवर्षे अस्माभ्यां कक्षायां बालकानां पाठितं। अस्तु अस्तु। पूर्व शतश्लोकान् न परन्तु 20 श्लोकान् पाठितवन्तः। एतत् किम्? अस्तु। तर्हि यदि अस्माकम् एतादृशम् अध्ययनं भवति खलु, तर्हि श्लोकानां स्मरणमपि बहु सुलभतया भवितुम् अर्हति। प्रत्येकस्य पदस्य परिचयः यदि सम्यक्तया भवति चेत् श्लोकस्य स्मरणमपि सुलभतया भवितुम् अर्हति। यथा तपस्वाध्यायनिरतं वाल्मीकि वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम्। क्षम्यतां, तपस्वी वाग्विदाम्बरं। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिर्पुङ्गवम् इति स्मरणे आगच्छति। श्रेष्ठः। मुनीनां पुङ्गवः मुनिपुङ्गवः मुनिपुङ्गवम् इति द्वितीयं। तत्र वाग्विदां विषये प्रत्येकः प्रश्नः न आवश्यकं वा? आमामामां, तत्रापि भवितुम् अर्हति। उत्तमः प्रश्नः। तर्हि आम्, यदि तत् स्थापयामः चेत् वरं नारदं, तर्हि अन्यः प्रश्नः भवितुम् अर्हति। केषां वरं भवतु नाम तथापि। उत्तमः प्रश्नः। अस्तु, तर्हि अन्वयः कः? इत्येव अन्वयः। यत्किमपि अस्माभिः अत्र चिन्तितमस्ति सः एव अन्वयः। इत्युक्ते वाक्यरूपेण श्लोकस्य लेखनम्। एतावदेव। तपस्वी वाल्मीकिः तपस्वाध्यायनिरतं वाग्विदाम्बरं मुनिपुङ्गवं नारदं परिपप्रच्छ। तर्हि भावार्थः कः? वदतु, स्वस्य भाषया किमपि वदतु इदानीम्। अग्रे एका विद्यामहोदया वक्तवती। सुनीता महोदया प्रयत्नं करोतु एकवारं। So Narada Muni Narada Muni परिप्रपच्छ तपस्वी वाल्मीकिः
तर्हि भावार्थस्य विषये किं कुर्मः? श्लोके साक्षात् यानि पदानि सन्ति तस्य समानार्थकपदानि चिन्तयित्वा वदामः। यथा तपस्वी इत्यस्य स्थाने अन्यत् किमपि योजयतु समानार्थं। तपस् करोति। आम् सत्यं। तर्हि तपस्वी इत्यस्य विषये अन्यत् पदमस्ति वा? तपोलीन। वदतु। तपोलीन। योगी। योगी इति चिन्तुं शक्नुमः। मुनिः। आम्। यतिः। यतिः इति अस्ति। जितेन्द्रियः। आम् तत्र एतस्य एकवारं भवतु अन्वेषणं कृत्वा तस्य समानार्थ। जटाधर इति तस्य वेशभूषायाः विषये विशेषः। तर्हि प्रायः अर्थः किमस्ति? तपस्यां यः करोति सः। यतिः इति प्रायः समानार्थः। तत् चिन्तयित्वा संयमी इत्यपि तपस्वी। Exact meaning we might not capture every time, but whatever is the closest. Valmiki. तदनन्तरं किम्? वाल्मीकिः मुनि तपस्वी यतिः अस्ति। नारद मुनि नारदं नारद वाक्विदं वरं नारदं। वाक्विदं मीन्स् वाग्विदाम् इत्युक्ते विद् इत्युक्ते यः वाग्विद् इत्युक्ते किं? विद् इत्युक्ते ज्ञानी। ज्ञानी एव। तर्हि अत्र वाक् इत्युक्ते किं? कस्य ज्ञानं? शास्त्राणामेव। वेदशास्त्रं। वेदशास्त्राध्ययनेषु वेदशास्त्रध्ययनज्ञानी। वेदशास्त्रं ध्ययनज्ञानी वरं नारदं वाल्मीकिमुनिः सम्यक् वक्तुं समर्थः इति न वा महोदय? न तथा नास्ति। अत्र सम्यक् वक्तुं तु बहवः जनाः शक्नुवन्ति खलु। ते शास्त्रेषु एव पारङ्गताः इति नास्ति। शास्त्रम् अज्ञात्वा एव अपि बहवः जनाः सम्यक् वक्तुं शक्नुवन्ति। यत्किमपि अस्ति सम्यक् वक्तुं शक्नुवन्ति। कार्यालये अपि सन्ति जनाः, राजकारणे बहवः सन्ति। अत्र तु वाग्वेद इत्युक्ते वेदाध्ययन अध्यापनादिषु इति अत्रापि दत्तमस्ति। मुनिपुङ्गवं मुनीनां श्रेष्ठं नारदं पृष्टवान्। विशेषणम् ऑफ द वाल्मीकि इज दिस अस्ति तपः स्वाध्याय निरन्तरं तपस् करोति इति। तपः स्वाध्याय निरतम्। नारदस्य विशेषणम् एतत्। वाल्मीकिः अपि तपस्वी, नारदः अपि तपसि निरतः। निरतः इत्युक्ते सर्वदा यत्र उद्युक्तः सः, सर्वदा कार्यरतः। कस्मिन् कार्ये कार्यरतः नारदः? तपसि, स्वाध्याये। तपसि इति कीदृशं रूपं? सप्तमी तपः इत्यस्य। तपः तपसि तपांसि। तपः इति नपुंसकलिङ्गपदं। तपसि निरतः, स्वाध्याये निरतः नारदः। स्पष्टं वा? एकस्मिन् समस्तपदे एव उक्तम् अस्ति। निरतः इत्युक्ते किम्? सदा सर्वदा कार्यरतः। रतः निश्चयेन रतः, निरतः सर्वदा तत्रैव उद्युक्तः, कार्यरतः। कस्मिन् कार्ये? तपसि, स्वाध्याये च। स्पष्टं वा? तर्हि अत्र भावार्थः तु वयं जानीमः। तर्हि भावार्थस्य विषये किं किं कुर्मः? प्रत्येकस्य पदस्य समानार्थं चिन्तयतु आरम्भे। तपस्वी एकवारं लिखामि अथवा
अस्य कः अर्थः यतिः इति चिन्तयतु उदाहरणार्थं हा तपः स्वाध्यायनिरतं स्वाध्यायनिरतं वसति कथं वदामः सर्वदा तपसि तप वेदाध्ययन स्वाध्यायने उद्युक्तः कस्य स्वाध्याय वेदाध्याय वेदाध्ययनेषु उद्युक्तः तत्परः तत्परः अपि समानार्थमेव उद्युक्तः तर्हि अत्र निरतम् अस्ति तस्मात् कारणात् उद्युक्तम् एकनिमिषम् अत्र निरतम् इति द्वितीयान्तं पदमस्ति खलु तस्मात् कारणात् अत्रापि तपवेदाध्ययनेषु उद्युक्तम् अत्रापि द्वितीयान्तमेव करोतु स्पष्टं वा प्रयोजनं न करोतु हा अत्र तथैव वाग्विदां वरम् इति कथं वदामः सामान्यतया वदामि चेत् ज्ञानीनाम् इति वदतु ज्ञानीनां श्रेष्ठं कस्य ज्ञानीनां शास्त्रज्ञानीनां वेदज्ञानीनाम् इति वदतु वेदज्ञानीनां शास्त्रज्ञानीनां श्रेष्ठं मुनिपुङ्गवं किं भवति मुनिश्रेष्ठ मुनीनां श्रेष्ठः मुनीनां क्षम्यतां मुनीनां श्रेष्ठं महोदय श्रेष्ठः इत्युक्ते सः एव प्रथमः न तु अन्यतमः इति उत्तमः सः एव इति उत्तमः आमामाम् अन्ये अपि भवितुम् अर्हन्ति अन्येषु प्रसङ्गेषु किन्तु अत्र तु तस्य आदरार्थे श्रेष्ठः इति उक्तमस्ति परिप्रप्रच्छ इत्युक्ते किं पृष्टवान् इति सुलभतया वक्तुं शक्नुमः तर्हि अत्र किं भवति पृष्टवान् इति अर्थः भावार्थे किं कुर्मः तपस्वी इत्यस्य स्थाने यतिः स्थापयतु यतिः वाल्मीकिः तपवेदाध्ययनेषु उद्युक्तं ज्ञानिनां श्रेष्ठं मुनीनां श्रेष्ठं नारदं पृष्टवान् इति वदतु स्पष्टं वा प्रत्येकस्य पदस्य समानार्थं पदानि प्रयुज्य एतस्य एव वाक्यस्य परिवर्तनं करोतु तद् भवति भावार्थः स्पष्टं वा कथं करणीयमिति प्रश्नः किमपि तर्हि अत्र स्थापयतु महोदय अत्र एव तावदेव अत्र स्थापयामः यथा समयस्य अभावात् अत्र न स्थापयामि अहं तर्हि स्पष्टं वा यतिः वाल्मीकिः तपवेदाध्ययनेषु उद्युक्तं वेदज्ञानिनां श्रेष्ठं नारदं पृष्टवान् इति लिखामः अत्र भावार्थे तदनन्तरं लिखामि वा अहमेव not needed father not needed अल भवन्तः कृत्वा अत्र स्थापयतु अहमिति डाक् शेर् करोमि तत्र लिखतु कृपया अनन्तरं निदर्शनं व्याकरणं किं किं भवति अत्र इति अस्माभिः द्रष्टव्यं तत्र प्रायः सेव् करोमि अस्तु उत्तमं डेस्क्टाप् मध्ये श्लोकः महोदय कृपया तत् सन्धिः डाक् अपि स्लैड् पवर् पायिण्ट् स्लैड् अपि कृपया शेर् न प्रेष्यतवान् वा अस्तु करोमि महोदय अवश्यं तर्हि व्याकरणं किं भवति अत्र इत्युक्ते प्रायः अत्र समासः यत्र भवति तत्र कीदृशः समासः तत्र अग्रिमायां कक्षायां विस्तरेण द्रक्ष्यामः एकवारं तर्हि प्रायः
समासः यत्र भवति कीदृशः समासः, के कृदन्ताः, के तद्धितान्ताः इत्यस्य रेकग्निशन् एव, अभिज्ञानमेव। तत्र किमपि विस्तरेण न लिखितव्यम्। इदानीं छन्दः तु सर्वत्र अस्यां रचनायाम् अनुष्टुपछन्दः एव। अनुष्टुपछन्दः, अनुष्टुप इत्युक्ते किम् इति प्रायः बहुकालात् पूर्वम् एकवारम् अहम् उक्तवान्। तस्यापि एकवारं चिन्तनं कुर्मः अग्रिमायां कक्षायां। कोशस्य विषये चिन्ता मास्तु। कोशस्य विषये इत्युक्ते अन्येषु कोशेषु बहवः कोशाः सन्ति। शब्दकल्पद्रुम, केशवकोशः, अमरकोशः, वैजयन्तीकोशः, एतादृशाः बहवः कोशाः सन्ति। तेषु कोशेषु प्रत्येकस्य पदस्य समानार्थाः के शब्दाः इत्यपि चिन्तनम् अपेक्षितमस्ति अस्माभिः। तु तस्य इदानीं किमपि प्रयोजनं नास्ति। तस्मात् कारणात् चिन्ता मास्तु। स्पष्टं वा? एतादृशी प्रक्रिया अवलम्ब्य अन्यान् श्लोकान् पठिष्यामः। So छन्दः meaning? Anushtupa meaning meter. Oh, okay. The reason we are able to chant this sloka in Gita tune and other tunes is because there is a certain meter here. There are 8 letters in every quarter, like 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. Okay. And there is a Laghu Guru also going on here. We can look at that in the next class. Astu tari atra स्थगयामः। प्रश्नः अस्ति वा किमपि कोऽपि? अस्तु, तर्हि अन्तिमायां प्रार्थनां करोतु कृपया। शैलजा महोदय करोतु, पेमाराजु महोदय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। हरि ओम। पुनर्मिलामः। धन्यवादाः। धन्यवाद। धन्यवादः। धन्यवादः महोदय।